किमनिष्यसि पाणिनि अष्टाध्यायीं ग्रन्थमन्विष्यामि। किमर्थं? व्याकरणं ज्ञातुं पुस्तकम् अन्विष्यामि। किमर्थम् अध्येतुम् इच्छसि व्याकरणम्? अहम् आयुर्वेदसंहिता पठितुम् इच्छामि। किमर्थम् एतत् श्रमम्? अत्र बहवः अनुवादिताः ग्रन्थाः सन्ति, तेषाम् अध्ययनं कुरु। सम्यक् अस्ति। प्रत्येकलेखकेन स्वज्ञानानुसारेण मूलसंस्कृतसंहितायाः भाषान्तरं कृतम्। अतः तत्र काचित् त्रुटिः भवितुं शक्यते, तथा मुद्रणत्रुटिः अपि भवितुं शक्यते। अतः किं कर्तव्यम्? एतदर्थं संस्कृतभाषायाः अध्ययनं कर्तव्यम्। तर्हि सर्वे किमर्थम् एतावत् परिश्रमं कुर्वन्ति? आं सम्यक् अस्ति, किन्तु आगामि 4 वर्षाः यः आयुर्वेदः पठनीयः अस्ति तदर्थं संस्कृत अध्ययनम् आवश्यकं वा? तदैव आयुर्वेदोक्तश्लोकरचना ज्ञातुं संस्कृत अध्ययनम् आवश्यकम् अस्ति। अस्माकं महाविद्यालये संहिता विभागान्तर्गत हस्तलिखित एवं दुर्लभग्रन्थसङ्ग्रहः विभागः अस्ति। अत्र बहवः दुर्लभग्रन्थाः तथा हस्तलिखितानि सन्ति। संस्कृताध्ययनेन पठनेन स्मृतिमेधावी भवति। संस्कृतोच्चार मंत्र श्लोक स्तोत्र श्रद्धयुक्तं कृत्वा वयं तस्य अनुभवं कर्तुं शक्नुमः। अस्मिन् विषये संशोधनम् अपि प्राप्तुं शक्यते। एतादृश सर्वग्रन्थानां दृश्यानां भाषान्तरं तथा संशोधनं करणम् आवश्यकम् अस्ति। एतत् सर्वग्रन्थाः संस्कृतभाषायां सन्ति। भारतदेशे एतादृशनाम हस्तलिखितनाम ताम्रचित्रनाम भोजपत्रनाम प्रत्येकं कदा मिलन्ति। ते संस्कृतभाषायां भवितुं शक्यते। तेषां भाषान्तरं संस्कृतविषयेण एव कर्तुं शक्यते। अतः देववाणी, गीर्वाण भारती, अमरभाषा इत्यादिभिः षड्वे व्यवह्रियते। एवं प्रकारेण संस्कृत अध्ययनस्य बहवः लाभाः वयं प्राप्तुं शक्नुमः। अतः आयुर्वेद अध्ययने संस्कृत शिक्षणम् अति महत्त्वपूर्णं वर्तते। धन्यवादः।